ओम नमो नारायण श्रीमन्नारायणाय नमः श्रीमद् वाल्मीकि रामायणम् बालकाण्डम् सप्तचत्वारिंशः सर्गः सप्तधा तु कृते गर्वे दिति परम दुःखिता सहस्राक्षम् दुरादर्शम् वाक्यम् सानुनया ब्रवीत सप्तधातु कृते गर्भे दिति परम दुखिता सहस्राक्षम दुरादशम वाक्यम सानुनया ब्रवीत ममापराधाद गर्भोऽयम् सप्तधा सकलीकृता नापराधो हि दिविस्तवा त्रिवलसूदन प्रियं त्वत्कृतम् इच्छामि मम गर्भे विपर्ये स्मरुतां सप्त सप्तानां स्थानपाला भवन्तु ते वात स्कंदाय मे सप्त चरन्तु दिवि पुत्रके मारुता इति विख्याता दिव्य रूपा मम आत्मजाः ब्रह्मलोकं चरत्विगे इन्द्रलोकं तथा प्रा दिव्यवायुरिति ख्यातस्तृतीयो अपि महायशाः चत्वारस्तु सुरश्रेष्ठे दिशो वेतो शासनात् संचरस्यन्ति भद्रं ते कालेन हि मम आत्मजाः त्वदृक्तेनयो नाम्ना वै मारुता इति विश्रुताः तस्यात्तद्वचनं श्रुत्वा सहस्राक्षा पुरन्दरः उवाच प्राञ्जलिर्वाक्यम् इतीदं बलसूदनः सर्वमेतद् यथोक्तं ते भविष्यति न संशयः विश्रस्यन्ति भद्रं ते देवरूपास्तवात्मजाः एवं तौ निश्चयं कृत्वा माता पुत्रो तपोवने जग्मतुस्त्रिदिवं रां कृतार्था विधि न श्रुतम् एवं तौ निश्चयं कृत्वा माता पुत्रो तपोविने जग्मतुस्त्रिदिवं रां कृतार्था विधि न श्रुतम् एष देशः सा काकुस्ते महेन्द्रया दूषितः पुरा दितिं यत्र तपः सिद्धामेयं परिचचार सः इक्ष्वाको वस्तु नर्व्याघ्रे पुत्रा परं धार्मिकाः अलम्बुसायाम् उत्पन्नो विशालिति विश्रुतः एतेन चासीदे स्थाने विशालिति पुरीकृता विशालस्य सुतो राम हेमचन्द्रो महाबलः सुचन्द्र इति विख्यातो हेमचन्द्रादनन्तरः सुचन्द्रतनयो राम धूम्रासु इति विश्रुतः धूम्रासुतनिश्चापि संज्ञा समुपद्येते चन्द्रस्य सुता श्रीमान् सहदेवा प्रतापवान् कुशाश्वा सहदेवस्य पुत्रा परं धार्मिकः कुशाश्वस्य महातेजः सोमदत्त्वा प्रतापवान् सोमदस्तु पुत्रस्तु काकुस्थिति विश्रुताः तस्पुत्रो महातेजः सम्प्रति सुप्रीमाम् आवसते परं प्रख्या सुमतिर्नाम दुर्जयः इक्ष्वाकुस्तु प्रसादेन सर्वे वैशालिका नृपाः दीर्घायुषो महात्मानो वीर्यवन्ताः सुधार्मिकाः यादरजनीमेकां सुखं स्वप्स्यामहे वयम् स्वः प्रभाते न श्रेष्ठे जनकं द्रष्टुम् अर्हसि सुमतस्तु महातेजा विश्वामित्रमुपागतं श्रुत्वा नरवरा श्रेष्ठा प्रत्यागच्छन् महायशाः सुमतिस्तु महातेजा विश्वमित्रमुपागतं श्रुत्वा नरवर श्रेष्ठा प्रत्यागच्छन् महायशाः पूजां च परमां कृत्वा सुपाध्यायः स बान्ध्वः प्राञ्जलिः कुशलं पृष्ट्वा विश्वामित्रं यथा ब्रवीत धन्योऽस्मुन् गृहीतोऽस्मि यस्य मे विषयं मुने सम्प्राप्तो दर्शनं च नास्ति धन्यतरो मम इत्यार्षे श्रीमद्रामायणे वाल्मीकि आदिकाव्ये बालकाण्डे सप्तचत्वारिंशः सर्गः ओम हरि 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 ओम